धीमते धीनाम विक्रियवतो वाग्देव्यै नमः। ओम भद्रं कर्णे विष्णुर्यामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्वस्तिवागं शस्तनोभिः विहेव देवहिरञ्जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शान्ति शान्ति शान्तिः। ओम यं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं भस्मि सत्यं भस्मि अवद्भवाम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवधरोत्तात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तद्बोधायते सर्वं जगदं तद्वत्तिष्ठति सर्वं जगदं तद्वियमेष्यति सर्वं जगदं मयि प्रत्येति त्वं भोगिनाथो नलोनिलो नपः त्वं चत्वारि वाहनानि त्वं गुणत्रयातीतः त्वं अपस्वात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सौर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुभरो गणाधीं पूर्वमुच्चार्य पद्माधीं सुतरन्तरम् अनुस्मारः अर्थेन्दुदशकं भागेन रुद्धम् एतत्सममनुस्वरूपम् रकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्मारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगम्भितासन्तिः शैखा गणेशविद्या गणकर्षिः निजगायत्री स्तन्तः श्रीमहागणपतिर्देवता। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं वदन्तं हस्तैर्विभ्राणं मोषकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं रक्तभाषकं रक्तगन्धाडलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च मृष्यादो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां परः। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने